నమో వెంకటేశాయ అందరికీ నమస్కారం ఈరోజు వీడియో ఆశీర్వచన శ్లోకం ఓం నమ శివాయ పెళ్ళి రోజులప్పుడు రోజులప్పుడు ఏ శుభ కార్యములలోనైనా పిల్లలను కానీ పెద్దలను కానీ ఆశీర్వదించేటప్పుడు చదవవలసిన ఆశీర్వచన శ్లోకం ఓం శతీవ पि निगमो भवति शतमिति शतं दीर्घमायुः मरुतयेना वर्धयन्ति शतमेनमेव शतात्मानां भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्वियशसे मम पयेन्द्रावती मपचितिमिहावः अयं मूर्धा परमेष्टि सुवचः समानानामुत्तमश्लोको अस्तु शतमानं भवति श आयुः पुरुषस्य तेन्द्रिय आयुः सेवेन्द्रिये प्रतिष्ठति सुदिनं सुदिनं जन्मदिनं तव सुदिनं सुदिनं भवतु मङ्गलम् सुदिनं सुदिनं जीव भव सुदिनं सुदिनं यशोवर्धनं विजयी भव सर्वत्र सर्वदा शतमानं भवति शतायुः पुरुषः स्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति ॐ नमः शिवाय ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు